रंग में रंगा हमारा। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। शंघाई सहयोग संघटनस्य इस्लामाबाद इत्यत्र उपवेशनम् अद्य। विदेशमन्त्री डॉ एस जयशंकरः भारतस्य पक्षम् उपस्थापयेत्। हरियाणा राज्ये भाजपा विधायकाः अद्य कुर्युः स्वनेतृचयनं। पर्यवेक्षकरूपेण अमित शाहः, मोहन यादवः च उपस्थितौ भवेताम्। श्वः भविष्यति शपथग्रहण समारोहः। उमर अब्दुल्ला इत्यसौ अद्य जम्मू कश्मीर प्रदेशस्य मुख्यमन्त्रित्वेन कुर्यात् शपथग्रहणम्। संयुतेः 8 अन्य विधायकाः अपि मन्त्रित्वेन शपथवचनं स्वीकुर्युः। महाराष्ट्रराज्ये प्रत्याशिनां नामविषये चर्चां कर्तुं भाजपा इत्येतस्य दलस्य केन्द्रीय निर्वाचनसमितेः उपवेशनम् अद्य। गतदिने प्रधानमन्त्रिणः उपस्थित्यां झारखण्डराज्ये नेतृनामसु अभवत् मन्थनम्। भारत न्यूजीलैंड दलयोः मिथः प्रथमा निकषस्पर्धा अद्य प्रभृति भवेत् समारब्धा। बेंगलुरु नगरे भवेत् स्पर्धा। अथ वार्ताः विस्तरेण। विदेशमन्त्री डॉ एस जयशंकरः पाकिस्तानदेशस्य यात्रायामस्ति। असौ अद्य इस्लामाबाद इत्यत्र शंघाई सहयोगपरिषदः शासनाध्यक्षाणां 23तमम् उपवेशनं सम्बोधयेत्। तत्रैव मध्याह्नानन्तरम् एस जयशंकरः सम्बद्धेषु प्रस्तावपत्रेषु हस्ताक्षरं कुर्यात्। अथ आधिकारिके भोजसमारोहे सहभागमपि कुर्यात्। तदनन्तरं डॉ एस जयशंकरः नूर इत्याख्यात् व्योमयानस्थलात् भारतं प्रति आगन्तुं प्रस्थानं कुर्यात्। अवधेयं यत् प्रायः 9 वर्षेषु एषः प्रथमः अवसरः अस्ति यदा भारतस्य विदेशमन्त्री पाकिस्तानदेशस्य यात्रां करोति। हरियाणा विधानसभा निर्वाचने भाजपा इत्येतत् दलम् अजस्रं तृतीयवारम् ऐतिहासिकं विजयम् अवाप्तवत्। विजयप्राप्तेः अनन्तरम् अधुना प्रशासनसङ्घटनस्य सज्जताः तीव्रीभूताः सन्ति। केन्द्रीयगृहमन्त्रिणः अमितशाहस्य नेतृत्वे अद्य महत्त्वपूर्णम् एकम् उपवेशनं भवेत्। एतस्मिन् उपवेशने मध्यप्रदेशस्य मुख्यमन्त्री मोहन यादवः अपि सम्मिलितः स्यात्। तावत् भाजपेति दलस्य विधायकाः स्वीयनेतुः निर्वाचनम् अद्य कुर्युः। सहैव मन्त्रिणां नामसु अपि चर्चा भवेत्। अवधेयं यत् हरियाणाराज्ये भाजपेति दलेन 90 विधानसभासनेषु 48 आसनानि विजितानि सन्ति। तत्रैव कांग्रेस दलेन 37 आसनानि विजितानि आसन्। नेशनल कॉन्फ्रेंस इति दलस्य उपाध्यक्षः उमर अब्दुल्ला इत्येषः अद्य प्रातः जम्मूकश्मीरस्य मुख्यमन्त्रित्वेन पदभारं सम्भालयेत्। इत्थम् उमर अब्दुल्ला इत्येषः केन्द्रशासितराज्यस्य जम्मूकश्मीरस्य प्रथमः मुख्यमन्त्री भविष्यति। श्रीनगरे आयोज्यमाने तदीयशपथग्रहणसमारोहे दलसंयुतेः अन्ये 8 विधायकाः अपि मन्त्रित्वेन शपथवचनं ग्रहीष्यन्ति। ध्येयं यत् शपथग्रहणात् प्राक् गतदिने कांग्रेस दलेन गुलाम अहमद मीर इत्येषः कांग्रेस दलस्य विधायकदलनेतृत्वेन चितः आसीत्। महाराष्ट्र झारखंड राज्ययोः विधानसभा निर्वाचनाय दिनाङ्कोद्घोषणं निर्वाचनायोगेन कृतम्। एतस्मिन् क्रमे आयोगेन हरियाणा जम्मू काश्मीर राज्ययोः उत्तमतया जातस्य निर्वाचनस्य अपि उल्लेखः कृतः। निर्वाचनायोगेन तावत् महाराष्ट्र राज्ये मतदानाय नवंबर मासस्य 20तमः दिनाङ्कः उद्घोषितः। तत्रैव नवंबर मासिके एव 23तमे दिनाङ्के मतगणना भविष्यति। अवधातव्यं यत् महाराष्ट्र राज्ये निर्वाचनम् एकस्मिन् एव चरणे भविष्यति। For Maharashtra, this will be in single phase. The
Notifications, date of notifications are in front of you. 22nd October would be date of notification. Last date of making nomination would be 29th October. Scrutiny on 30th October. And last date for withdrawal 4th, and date of poll in Maharashtra would be 20th 11. Counting would be on 23rd 11/24. निर्वाचनायोगेन झारखंड राज्ये तावत् चरणद्वये मतदानम् उद्घोषितम्। प्रथमे चरणे मतदानं नवंबर मासिके 13 दिनाङ्के भविष्यति। द्वितीये च चरणे मतदानं महाराष्ट्रराज्येन सह 20तमे दिनाङ्के भविष्यति। मतगणना तु नवंबर मासिके 23 दिनाङ्के भविष्यति। Jharkhand would be in 2 phases. The date of poll, first phase would be on, date of poll would be on 13th November, and the second phase would be along with Maharashtra on 20th November. So the date of issue of notification for Jharkhand phase 1 would be 18th, and for phase 2 would be 22nd along with Maharashtra. Nominations for phase 1 would be till 25th of October, and for phase 2 29th. This slide we will share with everyone. And date of poll would be 13th November and 20th November, both Wednesdays. And date of counting would be 23rd 11, that is Saturday. महाराष्ट्र झारखंड विधानसभा निर्वाचनाय दिनाङ्कोद्घोषणेन सह निर्वाचनायोगेन विविध राज्यानां 48 विधानसभासनानाम् अथ लोकसभासनयोः उपनिर्वाचनम् अपि उद्घोषितम्। नवंबर मासस्य 13 अथ 20तमे दिनाङ्के भविष्यति उपनिर्वाचनपरं मतदानम्। We have 48 ACs and 2 PCs in 15 states. They will also undergo the elections this time. All the 48 ACs and 2 PCs, the schedule would be like this. All the except 1 AC and 1 PC, where because of the festivities and some reason, all 47 ACs and 1 PC of Kerala would undergo the election along with the phase 1 of Jharkhand. प्रधानमंत्री नरेंद्र मोदी गतदिने नवदिल्ली स्थिते भारत मंडपम इत्यत्र आयोजितम् अन्ताराष्ट्रीय दूरसंचार संघस्य असेंबली इति कार्यक्रमं समारब्धवान्। एतत् सम्मेलनं 6G AI साइबर सुरक्षादिषु महत्त्वपूर्णेषु विषयेषु विचारादानप्रदानस्य मञ्चत्वेन अस्ति। अत्र कार्यक्रमे 90+ देशानां प्रायः 3,000+ प्रतिनिधयः सहभागितां समाचरन्ति। अत्रान्तरे प्रधानमंत्री नरेंद्र मोदी 8 इंडिया मोबाइल कांग्रेस इत्येतस्य सम्मेलनस्य अपि शुभारम्भं कृतवान्। एतत् हि सेमीकंडक्टर, साइबर सुरक्षा, ग्रीन टेक, सेटकॉम, इलेक्ट्रॉनिक्स विनिर्माण इत्यादिषु प्रकरणेषु चर्चायाः अग्रभूतः मञ्चः अस्ति। अत्र सम्मेलने 400 प्रदर्शकाः अथ प्रायः 20 अपि अधिकदेशाः सहभागितां समाचरन्ति। कार्यक्रमस्य शुभारंभ समारोहं संबोधयन् प्रधानमंत्री मोदी भारते दूरसंचार क्रांति क्षेत्रे संजातां प्रगतिं वर्णितवान्। अथ उक्तवान् यत् भारतेन प्रविधि प्रयोग पुरस्सरं जनजीवने स्वीकारात्मकं परिवर्तनं कृतमस्ति। समावेशेन समं सुरक्षां महत्त्वपूर्णां प्रतिपादयन् प्रधानमंत्री मोदी प्रविधिमालक्ष्य वैश्विकस्तरे मानक नियमानां निर्माणाय बलं प्रदत्तवान्। टेक्नोलॉजी के लिए वैश्विक स्तर पर डूज एंड डोंट्स बनाने होंगे। आज जितने भी डिजिटल टूल्स और एप्लीकेशंस हैं वो बंधनों से परे हैं, किसी भी देश की बाउंड्री से परे हैं। इसलिए कोई भी देश अकेले साइबर थ्रेट से अपने नागरिकों की रक्षा नहीं कर सकता। इसके लिए हमें मिलकर काम करना होगा। ग्लोबल संस्थाओं को आगे बढ़कर जिम्मेदारी उठानी होगी। राष्ट्रपति पदासीना द्रौपदी मुर्मुः त्रिदिनात्मिकीं यात्राम् उद्दिश्य अफ्रीका देशं गता अस्ति। उत्तरवर्ती अफ्रीका देशतः भारतीय राष्ट्रपतिः अद्य अफ्रीका संघस्य अध्यक्षदेशं
मॉरिटानिया इत्यत्र गच्छेत्। मॉरिटानिया देशं सम्प्राप्य राष्ट्रपतिः मॉरिटानिया देशस्य राष्ट्रपतिं मोहम्मद औलाद शेख अल गज़ौनी इत्यमुं मेलिष्यति। अथ द्विपक्षीयसम्बन्धसमेधनविषये चर्चां करिष्यति। सममेव राष्ट्रपतिवर्यः तत्र भारतीयसमुदायस्य सदस्यैः समं संवादमपि समाचरिष्यति। तत्रैव राष्ट्रपतिपदासीना द्रौपदी मुर्मुः गतदिने अल्जीरिया देशे सिदी अब्दुल्ला विज्ञान प्रौद्योगिकी पोल विश्वविद्यालयद्वारा आयोजिते कार्यक्रमे राजनीतिविज्ञाने मानदोपाधिं प्राप्तवती। अल्जीरिया देशस्य उच्चशिक्षामन्त्री कमल बदारी इत्येषः राष्ट्रपतिवर्यायै मानदोपाधिं प्रदत्तवान्। अत्रावसरे राष्ट्रपतिना कथितं यत् भारताल्जीरियादेशयोः सम्बन्धाः वर्षपुरातनाः सन्ति, अथ भविष्ये एषः सम्बन्धः इतोपि सुदृढः भविष्यति इति। उपराष्ट्रपतिः जगदीप धनखड़वर्यः गतदिने राजस्थानस्य जयपुरस्थिते बिड़ला ऑडिटोरियम इति सभागृहे आयोजितम् अन्ताराष्ट्रियसम्मेलनम् उद्घाटितवान्। एषः कार्यक्रमः बोर्ड ऑफ इंटरनल ऑडिट एंड मैनेजमेंट अकाउंटिंग, डिजिटल अकाउंटिंग एंड अश्योरेंस इति मण्डलपक्षतः आयोजितः आसीत्। उपराष्ट्रपतिः जगदीप धनखड़ः अद्य असम मेघालय राज्ययोः द्विदिवसीय यात्रायै गच्छेत्। उपराष्ट्रपतिः तत्र शिलांग स्थले मेघालय कौशल नवाचार रिपो हब इत्येतस्य यात्रां कुर्यात्, अथ एतस्य आधारशिलाम् अपि स्थापयेत्। तत्रैव उपराष्ट्रपतिः राज्ये IT पार्क इति उद्यानं गमिष्यति। सममेव असौ तत्रत्येन मुख्यमन्त्रिणा अथ वरिष्ठाधिकारिभिः सह मेलनमपि कुर्यात्। केन्द्रीय रक्षामंत्री राजनाथ सिंहः BLF स्टेशन इत्येतस्य शिलान्याससमारोहे सम्मिलितः अभवत्। कार्यक्रमं सम्बोधयन् रक्षामंत्री उक्तवान् यत् भारतं ध्वंसने नैव प्रत्युत संयोजने विश्वसिति। अत्रान्तरे सामुद्रिकक्षेत्रेषु सुरक्षास्थितिविषये रक्षामंत्री कथितवान् यत् भारतदेशः शान्तिप्रियः देशः अस्ति, परं निजसीमायाः सुरक्षायै सदैव सक्षमः अपि अस्ति एषः। अतः प्रतिवेशिदेशैः सामुद्रिकसीमाचक्रस्य पालनं कर्तव्यम् इति। संयुक्तराज्य अमेरिका इस्राएल देशः सञ्चेतितः, अथ कथितः यत् इस्राएल देशेन आगामिषु 30 दिनेषु गाजास्थले मानवीयसहायता संवर्धनीया भविष्यति। एवं नैव कृते सति सः संयुक्तराज्य अमेरिका देशात् शस्त्रास्त्राणाम् आपूर्ति समस्याम् अनुभविष्यति। रक्षा विभागस्य वरिष्ठाधिकारिणा सूचितं यत् संयुक्तराज्य अमेरिकायाः विदेशमन्त्री अथ रक्षामंत्री इस्राएल देशस्य स्वीय समकक्षद्वयम् आलक्ष्य पत्रमेतदर्थं प्रेषितवन्तौ, यतो हि सद्यः पूर्वमेव गाजावासिभ्यः प्रदीयमानायां सहायतायाम् अल्पता दृष्टिङ्गता आसीत्। भारत न्यूजीलैंड दलयोः मिथः त्रिस्पर्धात्मिकायाः निकषप्रतियोगिता श्रृङ्खलायाः अद्य प्रभृति समारम्भः भवेत्। स्पर्धा एषा बेङ्गलूरु स्थिते क्रीडाङ्गणे खेलिष्यते। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।